ॐ सरस्वतीं नमस्तुभ्यं वन्दे कामरूपिणीं विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अस्माकं विषयः अस्ति स्वामी विवेकानन्दः अर्थात् स्वामी विवेकानन्दस्य शिक्षादर्शनम्। सर्वप्रथमं परिचयः। स्वामी विवेकानन्दः वेदान्तस्य विख्यातः प्रभावशाली चाध्यात्मिकः गुरुः अवर्तन्त। तेषाम् उद्धरणं 63-अष्टादशतमे वर्षे कलकत्तायां जातं। परिवारे धार्मिकवातावरणमासीत्। बाल्यकाले एतेषां नाम दत्तनरेन्द्रनाथः इत्यासीत्। तेषां गुरुः रामकृष्णः परमहंसः अवर्तत। तैः स्वीयगुरोः नामाधारितं रामकृष्ण अभियानस्य स्थापना कृता। एषा संस्था अद्यापि स्वकार्यं कुर्वन्ती अस्ति। तैः अमेरिकादेशस्य शिकागोराज्ये सन् 93-अष्टादशतमे वर्षे आयोजिते विश्वधर्ममहासम्मेलने सनातनधर्मस्य प्रतिनिधित्वं कृतम्। अमेरिका-यूरोपीय च देशयोः भारतस्य वेदान्तदर्शनं स्वामी विवेकानन्दस्य प्रयासेनैव प्राप्तम्। येन प्रकारेण तैः समग्रविश्वं भारतस्य मूल आध्यात्मिकतया परिचयं प्रदत्तम्। 2021-तमे वर्षे तेषां देहः पञ्चतत्त्वेषु विलीनः जातः। 30 वर्षस्य अयमज्ञातनवयुवकः यदा 93-अष्टादशतमे वर्षे शिकागोराज्ये सर्वधर्मसम्मेलने उद्घाटनस्य सुअवसरे प्रकटीभूत्, तदा तस्य भव्याकृत्याः समक्षे अन्ये सर्वे प्रतिनिधयः विस्मारिताः। अमेरिकायाः देशवासिनः ये तस्य वर्णकारणेन एकं विरोधिपूर्वाग्रहं कुर्वन्तः स्मः, तस्य सुन्दरं बलिष्ठं च देहः, तस्य शालीनभङ्गिमां, प्रभावशालिनी मुद्रा, नेत्रयोः तेजः अपि च गम्भीरवाण्याः भव्यसङ्गीतेन सर्वे मुग्धाः जाताः इति रोमामरोलाम् एतेषां वचनम्। इदानीमस्ति जीवनोद्देश्यः। स्वामी विवेकानन्दैः भारतवासिभिः वीरः, कर्मठः, निर्भयश्च भवितुम् आह्वासितं। तैः कठोपनिषदस्य उत्तिष्ठ जाग्रत् प्राप्य वरान् निबोधत् इति मन्त्रेण भारतवासिनः पुरुषार्थी, साहसी च भवितुं प्रेरितं। तैरुक्तम् अरैज़्, अवेक् एण्ड् स्टाप् नाट् टिल् द गोल् इस् रीच्ड्। विवेकानन्दैः तत्कालीनशिक्षां निषेधात्मकं मन्यन्ते। तेषाम् अनुसारेण केवलं परीक्षामुत्तीर्णं करणीयमेव, अपि च सम्यक् भाषणकौशलमेव शिक्षा न भवति। विवेकानन्दैरुक्तं यत् या शिक्षा जनसाधारणं जीवनसङ्घर्षाय सिद्धकर्तुं न शक्नोति, या चरित्रं निर्मातुम् अशक्या, या समाजसेवायाः भावनां विकसितुं न शक्नोति, अपि च या सिंहवत् साहसमुत्पादितुम् असमर्था, सा शिक्षा निरर्थका, तस्याः को लाभः। विवेकानन्दोवाचः वयं सर्वत्र तस्याः शिक्षायाः प्रसारम् इच्छामः या मनुष्यं मुक्तं कुर्यात्, या मनुष्यस्य हितं कुर्यात्। शिक्षायाः अर्थः। ते शिक्षायाः अर्थः स्पष्टीकुर्वन् अकथयत् यत् शिक्षा पूर्णतायाः प्रकाशः वर्तते, या मनुष्ये पूर्वमेव विद्यमानः वर्तते। एजुकेशन इज द मैनिफेस्टेशन ऑफ द परफेक्शन ऑलरेडी रिच्ड इन मैन। स्वामी विवेकानंद महोदयेन लिखितं शिक्षायाः अर्थः सूचनाभिः भवति चेत् पुस्तकालयः विश्वस्य सर्वश्रेष्ठऋषयः विश्वकोशः च भवितुम् अर्हति। अतः तैरुक्तम् अस्माभिः एतादृशी शिक्षा दातव्या यया शिक्षया छात्राणां चारित्रिक मानसिक बौद्धिक विकासाः स्वावलम्बिनश्च भवेयुः।
We want that education by which character is normal, strength of mind is increased, and the intelligence is expanded, and by which can stand on someone's own feet. शिक्षोद्देश्यानि प्रथमे अस्ति पूर्णत्व पूर्णत्वस्य प्राप्तिः। शिक्षायाः मुख्यमुद्देश्यम् अन्तर्निहितपूर्णत्वस्य प्राप्तिः भवति। तेषां मतानुसारेण लौकिकम् आध्यात्मिकं च ज्ञानं मनुष्यस्य मनसि पूर्वकाले एव विद्यमानः भवति। तस्य उपरि स्थितम् आच्छादनस्य दूरीकरणस्य आवश्यकता वर्तते। द्वितीयमस्ति शारीरिकः मानसिकश्च विश्वासः। शिक्षायाः प्रमुखोद्देश्यं बालकानां शारीरिकं मानसिकं विकासः भवेत्, येन छात्राः निर्भीकाः बलिष्ठयोद्धा च भूत्वा देशप्रगत्यै स्वयोगदानं दातुं समर्थाः भवेयुः। तृतीयं वर्तते नैतिकः आध्यात्मिकश्च विकासः। स्वामिविवेकानन्दस्य मतानुसारं कस्यापि देशस्य महत्त्वं श्रेष्ठता च श्रेष्ठनागरिकाणां च उपरि आश्रिता भवति। श्रेष्ठनागरिकाणां निर्माणं नैतिकाध्यात्मिकविकासद्वारा एव सम्भवति। अतः बालकान् एतादृशी शिक्षा दातव्या येन छात्राणां नैतिकाध्यात्मिकविकासः भवेयुः। चतुर्थं वर्तते चरित्रनिर्माणम्। चरित्रनिर्माणं शिक्षायाः एकं प्रमुखम् अङ्गं वर्तते, येन विना श्रेष्ठशिक्षायाः कल्पना अपि कर्तुं नैव शक्यते। चरित्रनिर्माणार्थं विवेकानन्देन ब्रह्मचर्यव्रतस्य उपरि प्राबल्यं दत्तम्। पञ्चमं वर्तते बालकेषु आत्मविश्वासः, श्रद्धा, आत्मत्यागश्च भावनायाः विकासः। स्वामिविवेकानन्दः शिक्षया छात्रेषु आत्मविश्वासः, श्रद्धा एवं आत्मत्यागस्य भावनायाः विकासं वाञ्छति स्म। अतः तैः कठोपनिषदस्य मन्त्रेण उद्घोषितं यत् उत्तिष्ठत् जाग्रत् प्राप्य वरान् निबोधत्, अरैस् अवेक् एण्ड स्टॉप टिल द गोल इज अचीव्ड। षष्ठमस्ति अनेकत्वे एकत्वस्य भावनायाः विकासः। अस्माकं देशः विभिन्नसंस्कृतीनां धर्मावलम्बिनां मतावलम्बिनां च देशः वर्तते। भिन्नत्वे सति एकत्वम् अस्माकं देशस्य प्रमुखं वैशिष्ट्यं वर्तते। अतः अस्माभिः बालकानां कृते एतादृशी शिक्षा दातव्या, यया शिक्षया छात्रेषु ऐक्यभावनायाः विकासः भवेयुः। इदानीमस्ति पाठ्यक्रमः। स्वामिविवेकानन्दः आध्यात्मिकविकासमेव जीवनस्य परं लक्ष्यमिति मन्यन्ते, परं तैः लौकिकजीवनस्योपेक्षा न कृता। लौकिकविकासस्य कृते तैः पाठ्यक्रमस्य निर्माणमेव कृतः। भाषा, इतिहासः, भूगोलः, राजनीतिशास्त्रम्, अर्थशास्त्रं, गणितशास्त्रं, विज्ञानं, गृहविज्ञानं, मनोविज्ञानं, कृषि, क्रीडा, समाजसेवा, राष्ट्रसेवा इत्यादीनां विषयाणां स्थानं भवेयुः। आध्यात्मिकपाठ्यक्रमे साहित्यदर्शनं, धर्मशास्त्रं, नीतिशास्त्रं, भजनं, कीर्तनं, सत्सङ्गादि क्रियाकलापानां स्थानमपि भवेयुः। अग्रिमः बिन्दुः अस्ति शिक्षणविधयः। भौतिकज्ञानस्य प्राप्त्यर्थं प्रत्यक्ष अनुकरणव्याख्यानं, निर्देशनं, विचारविमर्शः इत्यादीनाम् आधुनिकशिक्षणविधीनाम् उपरि बलं दत्तम्। गुरुशिष्ययोः सम्बन्धः। स्वामिविवेकानन्दमहोदयानुसारेण शिक्षकस्य परिभाषा वर्तते यत् शिक्षकः एकः दार्शनिकः, मित्रं, पथप्रदर्शकश्च भवति, यः बालकमग्रे प्रचोदयितुं साहाय्यं करोति। Teacher is a philosopher, friend and guide, helping the educate the forward in his own way. स्वामी विवेकानन्दः स्वशिक्षां विकसति स्म। अतः तेषां मतम् आसीत् यत् प्रत्येकव्यक्तिः स्वस्य शिक्षको भवति। तेषां मतानुसारेण विद्यार्थिभिः ब्रह्मचर्यपालनं करणीयः, इन्द्रियाणाम् उपरि निग्रहः करणीयः, गुरुं प्रति श्रद्धा भवेयुः, गुरुशिष्यसम्बन्धः उत्तमो भवेयुः। अग्रिमः बिन्दुः वर्तते विद्यालयः। स्वामी विवेकानन्दः गुरुकुलपद्धतेः समर्थकः आसीत्।
आधुनिकपरिप्रेक्ष्ये ते एतादृशानां विद्यालयानां समर्थकाः आसन् येषु विद्यालयेषु बालकाः शारीरिक-मानसिक-आध्यात्मिकविकासस्य उपरि अधिकं ध्यानं दीयते। स्वामिविवेकानन्दस्य शिक्षादर्शनस्य वर्तमानसमाजे प्रासङ्गिकता। स्वामिविवेकानन्दस्य शिक्षादर्शने आदर्शवाक्यस्य प्रकृतिवादस्य प्रयोजनवादस्य च विचारधाराणां समन्वयम् आसीत्। प्रकृतिवादिनां सदृशं तेषां मतम् आसीत् यत् वास्तविकी शिक्षा प्रकृतौ सम्पर्के निवसन्तः प्राप्तुं शक्नुमः। आदर्शवादिनां सदृशं शिक्षायाः मुख्यमुद्देश्यं बालकस्य आध्यात्मिकविकाससम्पादनम् इति आसीत्। तर्हि निष्कर्षः किं जायते? वस्तुतः स्वामिविवेकानन्देन स्वशिक्षादर्शने पौर्वात्य-पाश्चात्य-विचाराणां समन्वयं कृतं। वस्तुतः ते आदर्शवादी आसन्। शिक्षायाः मुख्यमुद्देश्यं चारित्रिकविकासं मन्वन्ते स्मः। स्वामिविवेकानन्दस्य शिक्षायोगदानविषये डा.R.S. मणि महोदयस्य कथनम् आसीत्, His life mission was to advocate that people should be possessed of Shraddha, it means faith, of virya, courage, and attain to the knowledge of Atman and sacrifice their lives for the God of others. This was his wish and blessings. स्वामी विवेकानन्दः शिक्षाद्वारा मनुष्ये भौतिक आध्यात्मिकविकासश्च वाञ्छति स्म। ते शिक्षापाठ्यक्रमे धर्मं, दर्शनं, भजनकीर्तनं च अनिवार्यरूपेण अङ्गीकुर्वन्ति स्म। शिक्षक-छात्र-सम्बन्धविषये तेषां विचाराः परम्परागताः आसन्, परम्परावादी आसन्। गुरुकुलप्रणाली वर्तमानयुगे अव्यावहारिकः वर्तते, तथापि ते शिक्षां बालकेन्द्रितमिति मन्यन्ते स्म। चारित्रिकविकासं शिक्षायाः चरमलक्ष्यं भवति, अतः तैः आध्यात्मिकविकासेन साकं भौतिकविकासस्यपि महत्त्वं प्रदत्तं। धन्यवादः।